श्रीशङ्कराचार्य अष्टोत्तरशतनामस्तोत्रम् ध्यानम्। कैलासाचलमध्यस्थं कामिताभीष्टदायकं ब्रह्मादिप्रार्थनाप्राप्तदिव्यमानुषविग्रहं भक्तानुग्रहनैकान्तः शान्तः स्वान्तः समुज्ज्वलं सर्वज्ञं संयमीन्द्राणां सार्वभौमं जगद्गुरुं किङ्करीभूतभक्तैनः पङ्कजातविशोषणं ध्यायामि शङ्कराचार्यं सर्वलोकैकशङ्करम्। स्तोत्रम्। श्रीशङ्कराचार्यवर्यो ब्रह्मानन्दप्रदायकः अज्ञानतिमिरादित्यः सुज्ञानाम्बुधिचन्द्रमाः वर्णाश्रमप्रतिष्ठाता श्रीमान् मुक्तिप्रदायकः शिष्योपदेशनिरतो भक्ताभीष्टप्रदायकः सूक्ष्मतत्त्वरहस्यज्ञः कार्याकार्यप्रबोधकः ज्ञानमुद्राङ्कितकरः शिष्यहृत्तापहारकः परिव्राजाश्रमोद्धर्ता सर्वतन्त्रस्वतन्त्रधीः अद्वैतस्थापनाचार्यः साक्षात् शङ्कररूपभृत् षण्मतस्थापनाचार्यः त्रयीमार्गप्रकाशकः वेदवेदान्ततत्त्वज्ञो दुर्वादिमतखण्डनः वैराग्यनिरतः शान्तः संसारार्णवतारकः प्रसन्नवदनाम्भोजः परमार्थप्रकाशकः पुराणस्मृतिसारज्ञो नित्यतृप्तो महान् शुचिः नित्यानन्दो निरातङ्को निस्सङ्गो निर्मलात्मकः निर्ममो निरहङ्कारो विश्ववन्द्यपदाम्बुजः सत्त्वप्रधानः सद्भावः सङ्ख्यातीतगुणोज्ज्वलः अनघः सारहृदयः सुधीसारस्वतप्रदः सत्यात्मा पुण्यशीलश्च साङ्ख्ययोगविचक्षणः तपोराशिर्महातेजा गुणत्रयविभागवित् कलिघ्नः कालकर्मज्ञः तमोगुणनिवारकः भगवान् भारतीचेता शारदाह्वानपण्डितः धर्माधर्मविभागज्ञो लक्ष्यभेदप्रदर्शकः नादबिन्दुकलाभिज्ञो योगहृत्पद्मभास्करः अतीन्द्रियज्ञाननिधिः नित्यानित्यविवेकवान् चिदानन्दश्चिन्मयात्मा परकायप्रवेशकृत् अमानुषचरित्राढ्यः क्षेमदायी क्षमाकरः भव्यो भद्रप्रदो भूरि महिमा विश्वरञ्जकः स्वप्रकाशः सदाधारो विश्वबन्धुः शुभोदयः विशालकीर्तिर्वागीशः सर्वलोकहितोत्सुकः कैलासयात्रा सम्प्राप्तचन्द्रमौलिप्रपूजकः काञ्च्यां श्रीचक्रराजाख्ययन्त्रस्थापनदीक्षितः श्रीचक्रात्मकताटङ्कतोषिताम्बामनोरथः श्रीब्रह्मसूत्रोपनिषद्भाष्यादिग्रन्थकल्पकः चतुर्दिक्चतुराम्नाय प्रतिष्ठाता महामतिः द्विसप्ततिमतोच्छेत्ता सर्वदिग्विजयप्रभुः काषायवसनोपेतो भस्मोद्धूलितविग्रहः ज्ञानात्मकैकदण्डाढ्यः कमण्डलुलसत्करः गुरुभूमण्डलाचार्यो भगवत्पादसंज्ञकः व्याससन्दर्शनप्रीतो ऋष्यशृङ्गपुरेश्वरः सौन्दर्यलहरीमुख्य बहुस्तोत्रविधायकः चतुष्षष्टिकलाभिज्ञो ब्रह्मराक्षसमोक्षदः श्रीमन्मण्डनमिश्राख्य स्वयंभूजयसन्नुतः तोटकाचार्यसम्पूज्यो पद्मपादार्चिताङ्घ्रिकः हस्तामलकयोगीन्द्रब्रह्मज्ञानप्रदायकः सुरेश्वराख्यसच्छिष्य सन्न्यासाश्रमदायकः नृसिंहभक्तः सद्रत्न गर्भहेरम्बपूजकः
व्याख्यासिंहासनाधीशो जगत्पूज्यो जगद्गुरुः इति श्रीशङ्कराचार्य अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।